चिक्रोडा एवं पक्षिणः मध्ये सम्भाषणम्। अहम् अत्र नायिका अस्मि। अन्नभोजनाय मम अनुमतिं कोऽपि याचयेत्। किं त्वं किञ्चित् भोजनं दास्यसि कृपया? किम् आवां मिलित्वा प्रयत्नं कुर्वः? न सम्भवति। प्रतीक्षतु अस्तु। कियत् कालं प्रतीक्षितव्यं? किं मह्यं दास्यसि वा न? न, त्वं किं करिष्यसि? अहं प्रतीक्षिष्यामि। अहम् अधुना प्रयासं करोमि। अहो, किञ्चित् प्राप्तम्। किमर्थं मम अनुमतिं विना भोजनं खादितवान्? मा उद्घोषयतु। अहं बृहत् पक्षी अस्मि। चिन्ता नास्ति हे पक्षी। हे मित्र, शीघ्रम् आगच्छतु। चिक्रोडा अत्र नास्ति। अद्य शुभदिनम् अस्ति। यदि चिक्रोडा आगच्छति तर्हि आवां सूचयन्तु। अद्य आवां सह भोजनं कुर्वः। अहं बृहत् खण्डं खादितवान्। कथं गिलिष्यामि? त्वरया कदापि न खादतु। मन्दं भक्षयेत्। संविभागेन एव वास्तविकं सुखं भवति। किन्तु कथं ताम् एतत् अवगन्तुं शक्नुमः? एकः विचारः। भगवन्नाम जपेन सुलभतया परिवर्तनं भवितुं शक्यते खलु? सत्यं, तस्याः भोजनात् पूर्वं भोजनस्य पुरतः भगवन्नाम जपं कुर्मः। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। अहो, अद्य अधिकं भोजनं प्राप्तम्। अतीव स्वादिष्टम्। अहमेव सर्वं खादिष्यामि। अहम् अधिकं खादितवती। इदानीं किञ्चित् दूरमपि चलितुं न शक्नोमि। अत्रैव निद्रां करिष्यामि। मम प्रिय चिक्रोडे, किमर्थं त्वम् एवं वर्तसे? अहम् अधिकं प्रसन्नः भविष्यामि यदा भवती अन्यैः सह भोजनं विभजति। तव पूर्वजाः आनन्देन वानरैः सह सेवां कृतवन्तः। चिक्रोडाः वानराः मम प्रियाः पशवः। त्वमपि अन्यैः सह सुन्दरं वर्तसे प्रिये। हे रामप्रभो, स्वप्ने त्वां दृष्ट्वा अहं कियत् धन्या अस्मि। अवश्यं यथा इच्छसि भोजनं भागं करिष्यामि। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। इतः परम् अहं मित्रैः सह भोजनं संविभागं करिष्यामि। भो पक्षिमित्राः, कृपया आगच्छन्तु। कृपया निस्सङ्कोचेन भोजनं खादतु। अहो, किं मायामय परिवर्तनम्! भगवन्नाम जपेन एतादृशं मनःपरिवर्तनं भवति। सर्वदा भोजनम् अन्यैः सह संविभागं कृत्वा खादन्तु। वास्तविकसुखम् अनुभवन्तु। धन्यवादाः।